Chapter 1, Sloka 17. काश्यश्च परमेश्वासः काश्यश्च परमेश्वासः काश्यश्च परमेश्वासः शिखण्डी च महारथः शिखण्डी च महारथः शिखण्डी च महारथः काश्यश्च परमेश्वासः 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 शिखण्डी च महारथः दृष्टद्युम्नो विराटश्च दृष्टद्युम्नो विराटश्च दृष्टद्युम्नो विराटश्च सात्यकिश्च पराजितः सात्यकिश्च पराजितः सात्यकिश्च पराजितः दृष्टद्युम्नो विराटश्च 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 सात्यकिश्च पराजितः काश्यश्च परमेश्वासः शिखण्डी च महारथः दृष्टद्युम्नो विराटश्च सात्यकिश्च पराजितः. Please like and share this video because you could be instrumental in helping someone around the world recite the Srimad Bhagavad Gita, thereby helping them to have a life of unending opulence, victory and prosperity. This is mentioned in chapter 18, sloka 78. Yes, don't forget to buy my book, Leadership Can Be Child's Play. Namaste.